भक्तजनों, आज हम आपको न्याय के देवता भगवान शनिदेव जी का एक बहुत ही चमत्कारिक मंत्र सुनाने वाले हैं, जिसके जाप या श्रवण मात्र से आपकी समस्त बीमारियां दूर हो जाएंगी और अगर किसी कारण से आपका कोई कार्य अटका हुआ है तो वह भी बिना किसी उलझन के सुलझ जाएगा। भक्तजनों, शनिदेव जी का नाम सुनते ही सभी को लगता है कि शनिदेव सिर्फ दंड देते हैं, लेकिन भगवान शनिदेव को प्रसन्न भी किया जा सकता है और शनिदेव हर मुसीबत से आपको बचा लेते हैं। शनिदेव को कर्म फल दाता भी कहा जाता है। कहते हैं कि व्यक्ति के अच्छे बुरे कर्मों के अनुसार ही उन्हें फल देते हैं। ऐसा माना जाता है कि प्रतिदिन सच्ची श्रद्धा और भक्ति से शनिदेव की पूजा करने वाले भक्तों की सभी मनोकामनाएं पूर्ण होती हैं। शनिदेव की कृपा पाने के लिए यदि उनके मंत्रों का जाप किया जाए तो जीवन के सभी दुख दूर हो जाते हैं और घर में सुख समृद्धि आती है। शनिदेव के इस महामंत्र के जाप से साढ़े साती का दोष भी दूर होता है। साढ़े साती से ग्रसित व्यक्ति को इस शनि महामंत्र का 23,000 बार जाप करने से लाभ प्राप्त होता है। इस वीडियो में हमने भगवान शनिदेव जी के मंत्र का पूरा 108 बार जाप किया है। आप चाहे तो इस मंत्र का नियमित सुबह अपने मोबाइल में चलाकर पूरा 108 बार श्रवण कर सकते हैं। आप सभी भक्तजनों से निवेदन है कि अगर आपको यह वीडियो पसंद आया हो तो इस वीडियो को लाइक एवं हमारे चैनल पारस मंत्र को सब्सक्राइब कर लीजिएगा। साथ ही इस वीडियो को दूसरों को भी शेयर करें ताकि उनको भी इसका लाभ मिल सके और कमेंट बॉक्स में जय जय शनिदेव लिखना बिल्कुल भी ना भूले। भक्तजनों, भगवान शनिदेव जी का मंत्र इस प्रकार है। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। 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 नीलांजन समाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं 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 छायामार्तण्डसम्भूतं। तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं। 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 छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्।